विश्वानि देव सवितुर्दुर्तानि परासुव यद्भद्रं तन्न आसुव। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तद् एकवारं स्मरामः। बहुव्रीहि समासप्रकरणे स्मः। तत्र गतपाठे अस्माभिः सूत्रं पठितं क्यङ्मानिनोश्च इति। तस्य उदाहरणद्वयं दृष्टं। दर्शनीयां स्वभिन्नां काञ्चित् दर्शनीयां मन्यते दर्शनीयमानिनी इति। अपि च दर्शनीयां स्त्रियं मन्यते, आत्मानं दर्शनीयां स्त्रियं मन्यते इति दर्शनीयमानी चैत्रः। अत्र एतत्तु मानिन् शब्दपरतः पुंवत्वस्य उदाहरणं वर्तते। ततः पूर्वं क्यङि परतः अपि उदाहरणद्वयम् अस्माभिः पठितं। किम्? एनीवाचरति एतायते, श्येनीवाचरति श्येतायते इति। ततश्च पुंवद्भावनिषेधप्रकरणम् अस्माभिः आरब्धं वर्तते। नकोपधायाः इति सूत्रं तत्र पठितम्। कोपधायाः पुंवद्भावः न भवति। स्त्रियाः पुंवद्भाषित इत्यनेन प्राप्यमाणाः अथवा एतावत्पर्यन्तं यः पुंवद्भावः अस्माभिः पठितः, यत् पुंवद्भावविधानं पठितं, तेन पुंवद्भावविधानेन यत्किमपि पुंवद्भावः यदि प्राप्यते तर्हि सः कोपधायाः तु न भवति इति पठितं। तत्र तर्हि एकं वार्तिकमपि पठितम्। एतत् सूत्रान्तर्गतत्वेन एव कोपधः प्रतिषेधे तद्धितवुग्रहणम् इति वार्तिकं पठितम्। एवं खलु? नाम तत्र कोपधत्वे लब्धः यः ककारः वर्तते सः तद्धितप्रत्ययस्य सकाशादेव प्राप्तः स्यात्। अपि च कृत्सु चेत् वु सकाशादेव, अणुल् इत्यादि सकाशादेव प्राप्तः सः ककारः स्यात्। यत्र तु तद्धितककारः सः नास्ति, अपि तु णुलः वु इत्यस्य ककारः सः नास्ति, तत्र तु पुंवद्भावनिषेधो न भवति। तत्र तु पुंवद्भावनिषेधः न प्रवर्तते, पुंवद्भावः भवत्येव। तत् किम् उदाहरणं चेत् पाकाभार्या यस्य सः पाकभार्याः। अतः पाकाभार्या यस्य सः इत्यत्र विद्यमानः यः ककारः वर्तते पाक इत्यत्र, सः ककारः उणादिनिष्पन्नः वर्तते। यद्यपि डुपचष् धातोः घञ् इति प्रत्ययं कृत्वा अपि एकः ककारः लभ्यते, परन्तु तत्र पाकशब्दः यः घञा सिद्धः भवति, घञ् प्रत्यय द्वारा यः पाकशब्दः सिद्धः भवति, तस्मिन् पाकशब्दे तु धातोः चकारस्य कुत्वादिकं विधाय सः ककारः तत्र लब्धः भवति। पच इति धातोः, पच धातोः चकारस्य ककारः उपधः वृद्धिः पाक इति सिद्ध्यति घञ् सति। प्रकृते पाधातोः तत्र ककार क इति प्रत्ययान्तः पाक इति शब्दः निपात्यते। स च क प्रत्ययः औणादिकः वर्तते। अतः औणादिकत्वात् तस्य क प्रत्ययस्य प्रकृते पुंवद्भावस्य निषेधः न प्रवर्तते, पुंवद्भावः भवत्येव। अतः पाकभार्यः इति सिद्ध्यति इति प्रयोजनं वर्तते कोपधः प्रतिषेधे तद्धितवुग्रहणस्य इत्यस्य वार्तिकस्य। एवञ्च निषेधप्रकरणे एव वयं स्मः। तत्र अग्रिमः निषेधः अस्माभिः पठनीयः वर्तते। अग्रिमः निषेधः वर्तते संज्ञापूरण्योश्च इति। संज्ञा च पूरणी च, संज्ञापूरण्यौ तयोः, संज्ञापूरण्योः इति तत्र षष्ठी विभक्तेः द्विवचनं भवति। च इति अव्ययपदं भवति। तत्र तदेव स्त्रियाः पुंवद्भाषितपुंसकादनुम् इति अनुवर्तते। नकोपधायाः इत्यतः न इत्यनुवर्तते। अतः तत्र इदानीम् अग्रे सूत्रार्थः
द्रष्टव्यः वर्तते। सूत्रार्थः इत्थं कृतः वर्तते। अनयोर्न पुंवत् इति, नाम संज्ञा शब्दः यः वर्तते स्त्रीलिङ्गे विद्यमानः तस्य, अपि च पूर्णी शब्दः यः वर्तते तस्य च, पूर्णी इत्यत्र तदेव पूर्णप्रत्ययार्थः, पूर्णप्रत्ययान्तः शब्दः स्त्रीलिङ्गे यः, तस्य पुंवद्भावः न भवति। स्त्रियः पुंवद्भाषते इत्यत्र तु पूर्ण्यां परतः पुंवद्भावः न भवति इत्युक्तं। तदा तत्र तु पूर्ण्यां पूर्णी प्रत्यये परतः सति पुंवद्भावनिषेधः क्रियते स्म खलु। कल्याणी पंचमी यासां रात्रिणां, सा ताः रात्रयः कल्याणी पंचमा रात्रयः इति, तत् पूर्णी परतः भवति स्म। प्रकृते इदानीं पूर्णप्रत्ययान्तस्य शब्दस्य स्त्रीलिङ्गे विद्यमानस्य पुंवद्भावनिषेधस्य चर्चा वर्तते। अर्थात् पूर्णप्रत्ययान्तः शब्दः स्त्रीलिङ्गस्थः अर्थात् पूर्णी इदानीं पूर्वपदत्वेन अत्र भविष्यति, पूर्वपदत्वेन तद् लप्स्यते इति, तद उदाहरणे स्पष्टी भविष्यति। अतः किं कथयति, अनयोर्न पुंवत्, अनयोः पुंवत्वं न भवति, तस्य उदाहरणं द्रष्टव्यं वर्तते। कथयति व्याख्याता तत्र कथं प्रविशति एतत् सूत्रप्रपञ्चम् इति चेत् तत् कथयति किं, ननु दत्ता शब्दस्य संज्ञात्वेन एकद्रव्यनिवेशितया भाषितपुंस्कत्वाभावात् स्त्रियाः पुंवत् इत्यस्य प्रसक्तेः एव अभावात् किं तन्निषेधेन, नाम एषः साक्षात् तत्र सिद्धान्ते प्रविष्टवान्। वयम् आदौ रूपसिद्धिं कृत्वा आगच्छामः। रूपद्वयं प्रदत्तं वर्तते मूले, किं नाम संज्ञा शब्दस्य निषेधः, पुंवद्भावप्राप्तेः निषेधविधानस्य रूपद्वयम्, दत्ताभार्यः दत्तामानिनी इति। तत्र दत्ता भार्या यस्य सः दत्ताभार्यः भवति, न तु सः दत्तभार्यः भवति। दत्तभार्यः इति असाधुप्रयोगः, एवं किल। तर्हि दत्ता भार्या यस्य इत्यत्र पश्यन्तु, दत्ता इति शब्दः यः अस्ति सः शब्दः संज्ञाशब्दः वर्तते। संज्ञाशब्दः वर्तते इति कृत्वा तस्य पुंवद्भावः यः प्राप्तः केन, स्त्रियाः पुंवद्भाषितपुंसकादनौ इत्यनेन, सः पुंवद्भावः न संज्ञापूर्ण्योश्च इत्यनेन निषिध्यते। अतः पुंवद्भावः न भवति। पुंवद्भावे सति पुंवद्भाव निषेधे सति तत्र दत्ता इत्यत्र टाप् तथैव श्रूयते, टाप् न गच्छति। कुतः? स्त्रीलिङ्गस्य तथैव सत्वात् तस्य पुंवद्भावविधानाभावात्। एवञ्च दत्ता भार्यः इति सिद्ध्यति। एवमेव अन्यः प्रयोगः दत्ता मानिनी। अत्र विग्रहः कथं क्रियते चेत्, आत्मानं दत्तां मन्यते, दत्ता मानिनी, यथा अस्माभिः पूर्वं रूपाणि पठितानि एव, दर्शनीय मानिनी इत्यादीनि। तर्हि प्रकृतेपि आत्मानं दत्तां मन्यते या सा दत्ता मानिनी। प्रकृतिमानिन् शब्दपरतः क्यङ्मानिनोश्च इत्यनेन सूत्रेण पुंवद्भावः प्राप्तः, परन्तु तस्य पुंवद्भावस्य प्रकृते संज्ञापूर्ण्योश्च इत्यनेन निषेधः क्रियते। कुतः? दत्ता इति शब्दः संज्ञाशब्दः वर्तते इति कृत्वा। अतः पुंवद्भावः न भवति यदि दत्तामानिनी इति प्रयोगः श्रूयते। दत्तामानिनी इत्यत्र समासस्य प्रक्रिया अन्या सर्वापि पूर्वमेव, उपपदसमासस्य प्रक्रिया सर्वापि पूर्ववदेव, या प्रक्रिया अस्माभिः गतपाठे तत्र दर्शनीयमानिनी इत्यादिषु दृष्टा। अतः अत्र प्रक्रियायां विशेषः नास्ति, विशेषः अयमेव वर्तते, नाम पुंवद्भावः प्रकृते प्राप्तः क्यङ्मानिनोश्च, परन्तु प्रकृते संज्ञापूर्ण्योश्च इत्यनेन सः पुंवद्भावः निषिध्यते। एवं खलु। एतत्तु उदाहरणद्वयं संज्ञा
शब्दस्य पुंवद्भाव प्राप्तेः निषेधपरकम्। इदानीम् अत्र उदाहरणद्वये कश्चन विचारः वर्तते। विचारः कः वर्तते नाम दत्ताशब्दः संज्ञाशब्दः वर्तते। संज्ञाशब्दः वर्तते इति कृत्वा तस्य नित्यस्त्रीलिङ्गत्वात् तत्र भाषितपुंस्कत्वं न भवति। संज्ञाशब्दः खलु, कस्यचित् नाम वर्तते खलु, अतः तस्य स्त्रीलिङ्गत्वं वर्तते इति कृत्वा भाषितपुंस्कत्वं न भवति। भाषितपुंस्कत्वं न भवति तर्हि दत्ता भार्यः इत्यत्र भाषितपुंसकादनौ समानाधिकरणे स्त्रियः पुंवद्भाषित इत्यस्य इत्यनेन पुंवद्भावस्य प्राप्तिः न भवति। एवमेव क्यङ्मानिनौश्च इत्यनेन दत्तामानिनि इत्यत्रापि पुंवद्भावस्य प्राप्तिः न भवति इति। तर्हि कथं यदि प्राप्तिरेव नास्ति तर्हि नाम पुंवद्भावस्य यदि प्राप्तिरेव नास्ति तर्हि किं तस्य निषेधेन, तर्हि निषेधोऽपि कुतः इति एतं विचारं ननु इति कृत्वा कथयन्नस्ति। कः व्याख्याता, पश्यन्तु किं कथयति। ननु दत्ताशब्दस्य संज्ञात्वेन, नाम दत्ताशब्दः संज्ञाशब्दः वर्तते, एकद्रव्यनिवेशितया, एकद्रव्ये एव तस्य संज्ञाशब्दस्य निवेशः भवति, नाम एकस्मिन् द्रव्ये एव तस्य प्रवृत्तिनिमित्तकत्वं भवति। भाषितपुंस्कत्वाभावात्, नाम तस्य भाषितपुंस्कत्वं नास्ति, नाम अन्यत्र अन्यस्मिन् लिङ्गे तस्य तुल्यप्रवृत्तिनिमित्तत्वं नास्ति, अतः भाषितपुंस्कत्वं तस्य नास्ति। तर्हि भाषितपुंस्कत्वाभावः कुतः? संज्ञाशब्दः खलु, अतः यदि तु संज्ञाशब्दः न स्यात् तर्हि तु अस्तु, तर्हि तु भाषितपुंस्कत्वम् अस्य भवितुम् अर्हति स्म, परन्तु भाषितपुंस्कत्वाभावात् नाम भाषितपुंस्कत्वं नास्ति अस्य एकद्रव्यनिवेशितया, नाम एकस्मिन् द्रव्ये एव प्रवृत्तिनिमित्ततया अस्य भाषितपुंस्कत्वं नास्ति इति कृत्वा स्त्रियाः पुंवद्भाषितपुंसकादनौ इत्यस्य प्रसक्तेः एव अभावात्, नाम तस्य प्रवृत्तिरेव न भवति खलु, तस्य प्रवृत्ति एव न भवति इति। किं तन्निषेधेन, तर्हि तस्य निषेधेन किं, तस्य निषेधः प्रकृते न प्रवर्तते, तस्य निषेधेन किं प्रयोजनम् इत्यर्थः। यदा पुंवद्भावस्य प्राप्तिरेव नास्ति तर्हि तस्य निषेधः कुतः इति उच्यते खलु। अतः एतादृश तत्र शङ्कायां जातायां कथयति, समाधानं कथयति। समाधाने कथयिष्यते भोः एषः संज्ञाशब्दश्चेदपि अस्य तत्र शब्दत्वे सत्यपि अस्य भाषितपुंसकत्वं वर्तते, तत् कथं तद् युक्त्या प्रतिपाद्यते। युक्तिः प्रबला एव अस्ति, अतः कथयति अग्रे किम् दानक्रियानिमित्तः इति मूले उक्तं। किं दानक्रियानिमित्तः स्त्रियां पुंसि च संज्ञाभूतोऽयमिति भाषितपुंसकत्वमस्ति। संज्ञाभूतः अयम् इति कृत्वा भाषितपुंसकत्वम् अस्ति अस्य शब्दस्य, नाम दानक्रियानिमित्तः स्त्रियां पुंसि च एषः शब्दः श्रूयते। कः? दत्ता, दत्तः इति। नाम संज्ञाशब्दः अस्ति चेदपि दाननिमित्तः सन् अयं शब्दः स्त्रीलिङ्गे अपि श्रूयते, पुल्लिङ्गे अपि श्रूयते। पुल्लिङ्गे अपि संज्ञात्वेन श्रूयते, स्त्रीलिङ्गे अपि संज्ञात्वेन श्रूयते। केचन संज्ञाशब्दाः एतादृशाः भवन्ति, ते संज्ञाशब्दाः केवले स्त्रीलिङ्गे एव श्रूयन्ते अथवा केवले पुल्लिङ्गे एव श्रूयन्ते, एवं खलु। परन्तु केचन संज्ञाशब्दाः तादृशाः भवन्ति, ते काञ्चित् क्रियान्निमित्तीकृत्य स्त्रीलिङ्गे अपि श्रूयन्ते, नपुंसकलिङ्गान्तरे अपि श्रूयन्ते। तर्हि प्रकृते दत्तशब्दः तादृशः वर्तते, सः दानक्रियां निमित्तीकृत्य स्त्रीलिङ्गे अपि श्रूयते, पुल्लिङ्गे अपि श्रूयते। अतः तस्य दानक्रियान्निमित्तीकृत्य प्रवृत्तिनिमित्तकत्वं यद् वर्तते तद् लिङ्गद्वये अपि समानरूपेण भवति। अतः तुल्यप्रवृत्तिनिमित्तकत्वम् अस्य वर्तते। तुल्यप्रवृत्तिनिमित्तकत्वं यदा जायते तदा अस्य भाषितपुंसकत्वम् अपि सम्भवत्येव। भाषितपुंसकत्वं यदि अस्ति तर्हि तत्र
स्त्रियाः पुंवद्भाषित इत्यादि सूत्रेण तत्र पुंवद्भावस्य प्राप्तिरपि भवत्येव। अतः तत्र अयं निषेधोऽपि सार्थकः भवति इति उच्यमानं वर्तते। अस्याः एव पङ्क्तेः व्याख्यानं कुर्वन् अग्रे कथयति व्याख्याता, दत्तशब्दोऽयं डित्थादिशब्दवन्न, नाम डित्थादयः यथा शब्दाः भवन्ति तद्वद्न, नाम यथा डित्थ इति यथा संज्ञा क्रियते, डित्थ इति संज्ञा अस्य एव वर्तते, अन्यस्य न भवितुम् अर्हति इति संज्ञा विशिष्टा विशेष संज्ञा शब्दाः ये भवन्ति तद् एकस्य एव पदार्थस्य कृते उक्ताः यथा भवन्ति तद्वत् एषः शब्दः नास्ति इति। नाम काचित् वर्तते तस्याः कृते एव एषः दत्ता इति शब्दः प्रयोक्तुं शक्यते, तस्य लिङ्गान्तरे सुतरां प्रयोगः एव न भवति इति अस्य शब्दविषये नास्ति। शब्दवन्न अग्रे कथयति, किन्तु दानक्रियां पुरस्कृत्य एव स्त्रियां पुंसि च संज्ञाभूतः प्रवृत्तः। अयं शब्दः दानक्रियां पुरस्कृत्य, नाम दानक्रियाम् आश्रित्य एव पुल्लिङ्गे अथवा स्त्रीलिङ्गे एषः प्रवृत्तः भवति इति। अतः कथयति, अतः तस्य भाषितपुंसकत्वात् पुंवत्वे प्राप्ते, अतः भाषितपुंसकत्वं तस्य अस्ति एव, अतः पुंवत्वं प्राप्तं भवति। केन? स्त्रियाः पुंवद्भाषितपुंसकादनम् इत्यनेन पुंवत्वे प्राप्ते निषेधोऽयम् इत्यर्थः। अयं निषेधः आरभ्यते कः? संज्ञापूरण्योश्च इति। कस्मिन् उदाहरणे? दत्तावहार्यः इत्यस्मिन् उदाहरणे। अन्यथा तत्र निषेधस्य तत्र प्रयोजनम् एव न स्यात् खलु। अस्मिन् उदाहरणे, अन्यस्मिन् उदाहरणे तु प्रयोजनं नितान्तं स्यादेव। अहं चिन्तयामि यावत् सीता काचिद् अस्ति, सा संज्ञा वर्तते, सा संज्ञा श्रीरामस्य, भगवतः श्रीरामस्य पत्न्याः वर्तते। अतः सीता भार्या यस्य इत्यत्र परन्तु तत्र सत्यं, तत्र पुंवद्भावस्य प्राप्तिः नास्ति। सत्यं सत्यं, तदुदाहरणम् अत्र न भवति। तत्र तु पुंवद्भावस्य प्राप्तिः एव न स्यात् यदि सीता शब्दः लिङ्गान्तरे नास्ति। सत्यं, तत्र सीता भार्यः इत्येव। अत्र यदि निषेधः वक्तव्यः, सत्यम्, अतः विचिन्त्य एव शास्त्रकारेण इदम् उदाहरणं स्वीकृतं वर्तते। अत्र यदि निषेधः वक्तव्यः संज्ञापूरण्योश्च, तर्हि तादृशसंज्ञाशब्दः एव उदाहरणत्वेन द्रष्टव्यः, यस्य संज्ञा शब्दस्य तत्र पुंवद्भावस्य प्राप्तिरपि भवति। अतः स च संज्ञा शब्दः प्रकृते दत्ता इत्येव वर्तते। तस्य च भाषितपुंसकत्वात् पुंवद्भावः प्राप्तः भवति। अतः एतेन संज्ञात्वेन तस्य निषेधः क्रियते। अतः संज्ञाशब्दस्य सार्थकत्वम् एतस्मिन् सूत्रे भवति, संज्ञापूरण्योश्च इत्यत्र। भवतु, एतावता अस्माभिः विचारः कृतः संज्ञापूरण्योश्च इति सूत्र विषये। इदानीं वयं क्षन्तव्यः, संज्ञापूरण्योश्च इत्यस्मिन् सूत्रे अपि संज्ञाशब्दस्य पुंवद्भावनिषेधविषयस्य उदाहरणम् एतावता अस्माभिः दृष्टं वर्तते। अधुना वयं तत्र पूरण्याः प्राप्तस्य पुंवद्भावस्य निषेधस्य उदाहरणम् अग्रे पश्यामः। तत्र कथयति किं व्याख्याता, पूरण्याः पुंवत्व निषेधम् उदाहरति। पूरणी संख्या या वर्तते तस्याः पुंवत्वस्य निषेधः इदानीम् अग्रे उदाह्रियमाणः वर्तते। कः? पञ्चमी भार्यः इति। कथं विग्रहः? पञ्चमी भार्या यस्य इत्येवं विग्रहः। तत्र अयं रीत्या विग्रहः क्रियते। तत्र उच्यते, कथयति तत्र, अत्र स्त्रियाः पुंवति प्राप्तं निषिध्यते तावदेव। पञ्चमी भार्या यस्य समानाधिकरणत्वं वर्तते। अतः स्त्रियाः पुंवद्भाषितपुंसकादनौ समानाधिकरणे स्त्रियामपूर्णी प्रियादिषु। परतः पूर्णी भिन्नः शब्दः वर्तते। कः? भार्या। प्रियादिषु अपि सः न पठितः शब्दः कः? भार्या। अतः पूर्वं विद्यमानस्य पूर्णी प्रत्ययान्तस्य स्त्रीलिङ्गस्य तत्र पुंवद्भावस्य प्राप्तिः जाता।
पुंवद्भावः यदि स्यात् तर्हि तु पंचमी भार्यः इति प्रयोगः न स्यात्, पंचमभार्यः इति प्रयोगः स्यात्। पंचमभार्यः इति प्रयोगस्तु अनिष्टः। अतः तत्र संज्ञापूरण्योश्च इत्यनेन सूत्रेण प्राप्तस्य पुंवद्भावस्य निषेधः उच्यते इत्यर्थः। अतः पंचमी भार्यः इति सिद्ध्यति। एवमेव पंचमी पाशा इति उदाहरणान्तरं दीयते। तत्र पंचमी पाशा नाम तदेव निन्दिता इत्यर्थः भवति। पंचमी भार्या यस्य सः इत्यस्य तु अर्थः ज्ञातः एव स्यात्। नाम एषा भार्या अस्य पंचमी अस्ति, नाम एका द्वितीया तृतीया चतुर्थी पंचमी भार्या अस्ति इति तत्र अर्थसङ्गतिः भवति। एवमेव प्रकृते पंचमी पाशा कथयति अग्रे, निन्दिता पंचमी किम् उदाहरणं, पंचमी पाशा, पंचमी कथं विग्रहः तस्य, पंचमी पाशा यस्य खलु विग्रहः कर्तव्यः। तत्र नैव तथा न अत्र बहुव्रीहि समासत्वेन विग्रहः न भविष्यति। सत्यं कथयन् अस्ति व्याख्याता एव, पंचमी पाशेति निन्दिता पंचमी इत्यर्थः। नाम या पंचमी वर्तते सा निन्दिता वर्तते इति। सत्यं। तर्हि तत्र पंचमी इति शब्दात् अग्रे कथयति व्याख्याता एव कथयन् अस्ति, याप्ये पाशपु इत्यनेन सूत्रेण पाशप् इति प्रत्ययः भवति। अस्माभिः पूर्वं पठितः परिगणनवार्तिकेषु अयमपि विषयः अस्माभिः पठितः आसीत्, भवन्तः स्मरेयुः। रूपपाशपौ इति द्वयोः तत्र परिगणनं कृतम् आसीत्। अतः दर्शनीयपाशा इति प्रयोगः तत्र पठितः आसीत्। अतः अत्र पंचमी पाशप् इति अस्ति। तर्हि प्रकृते पंचमी इति पूर्णी वर्तते, नाम पूर्णार्थकसङ्ख्या संख्यान्तः अर्थात् पूर्णप्रत्ययार्था एषा संख्या वर्तते। तर्हि का स्थितिः जायते, पंचमी पाश इति पाशप इति प्रत्ययः तत्र कथयति। अत्र तसिलादिष्वाकृत्वसुचः इति प्राप्तं पुंवत्वं निषिध्यते इति। तसिलादिष् तदेव पाशप् इति परिगणनवार्तिक सहकारेण तसिलादिष्वाकृत्वसुचः इत्यनेन तत्र यथा अस्माभिः दर्शनीयपाशा इति प्रयोगः पुंवद्भावं विधाय निर्मितः आसीत्, तेन सूत्रेण पुंवद्भावं कृत्वा तद्वत् प्रकृतेऽपि पुंवद्भावः स्यात्। परन्तु पुंवद्भावः यदि स्यात् तर्हि पंचमपाशः इति अनिष्टप्रयोगः स्यात्। प्रयोगस्तु अपेक्षितः पंचमी पाशा इति। अतः संज्ञापूरण्योश्च इत्यनेन तसिलादिष्वाकृत्वसुचः इत्यनेन प्राप्तः पुंवद्भावः निषिध्यते। अतः पंचमी पंचमी पाश इति आयाति, तत्र अदन्तत्वाट्टापि सति पंचमी पाशा इति प्रयोगः सिद्ध्यति इत्यर्थः। एवं खलु एतावान् विशेषः अस्मिन् द्वितीये निषेधे वर्तते। इतः परम् अस्माभिः अन्यः कश्चन निषेधः पुंवद्भावस्य पठनीयः वर्तते। ततः परं निषेधद्वयम् इतोपि वर्तते। आहत्य निषेधत्रयम् इतोपि पुंवद्भावस्य अस्माभिः पठनीयं वर्तते। ततः परं वयं बहुव्रीहि समासविधायकानि अवशिष्टानि सूत्राणि पठिष्यामः। ततः परं वयं बहुव्रीहौ समासान्तप्रत्ययान् पठिष्यामः। ततः परं वयं बहुव्रीहि सम्बद्धाः काश्चन इतोपि अन्याः व्यवस्थाः पठिष्यामः। भवतु, अस्तु। तर्हि सद्यः अग्रिमं पुंवद्भावनिषेधं पठामः। तत्र सूत्रं भवति, इत्थं भवति, वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति अस्ति सूत्रम्। तत्र सूत्रस्य पदच्छेदः आदौ अवधानेन द्रष्टव्यः, ततः सूत्रार्थावगमे प्रवृत्तिः कर्तव्या। तत्र कथ्यते वृद्धिनिमित्तस्य इति षष्ठीविभक्तेः एकवचनं भवति इति।
तत्र कथयति वृद्धेः निमित्तम् अर्थात हेतुः इह विग्रहः तस्य वृद्धि निमित्तम् कथं विग्रहः कर्तव्यः व्याख्यात्रापि विग्रहः दर्शितः सः विग्रहः इतोपि सूक्ष्मतया ज्ञातव्यः वृद्धेः निमित्तं वृद्धि निमित्तम् अतः वृद्धेः निमित्तं यस्मिन् सः वृद्धि निमित्तः अतः तस्य वृद्धि निमित्तस्य इति तर्हि प्रकृते निमित्तं नाम हेतुः इति अवगन्तव्यम् वृद्धेः निमित्तं यस्मिन् सः वृद्धि निमित्तः तर्हि तत्र सः कः सः तद्धितः तत्र तद्धितस्य इति वक्ष्यते अग्रे अतः निमित्तं प्रकृते हेतुः हेतुः अर्थात् कारणं तद्वयं जानीमः अग्रिमं पदं भवति वृद्धिनिमित्तस्य च इति अव्ययपदं भवति ततः अग्रिमं पदं भवति तद्धितस्य इति षष्ठीविभक्तेः एकवचनं भवति तद्धितशब्दस्य विग्रहः शब्दाधिकारप्रकरणे क्वचित् तद्धिताः इति अधिकारः आरप्स्यते खलु शब्दाधिकारप्रकरणे वा स्त्रीप्रत्ययप्रकरणे वा क्वचित् आरभ्यते प्रायः स्त्रीप्रत्ययप्रकरणे तत्रैव तद्धिताः इत्यस्य अर्थविवरणं कृतमस्ति विशेषेण विस्तरेण तद्धिताः तद्धितप्रकरणस्य आरम्भसमये कथयिष्यामः तद्धित इत्यत्र कः विग्रहः कथं तत्र सङ्गतिः तस्य विग्रहस्य च प्रकृते तद्धितप्रत्ययाः अत्र ग्राह्याः तद्धितप्रकरणस्थाः विषयः तद्धितप्रकरणस्थः प्रत्ययः प्रकृते ग्राह्यः अग्रिमं पदं भवति सूत्रे चतुर्थं पदम् अन्तिमं च पदम् अरक्तविकारे इति कथयति रक्तञ्च विकारश्च व्याख्याता कथयति रक्तञ्च विकारश्च रक्तञ्च विकारश्च इति समाहारद्वन्द्वः इति कथयति समाहारः प्रकृते विवक्षितः वर्तते अतः रक्तञ्च विकारश्च रक्तविकारम् एवं खलु न रक्तविकारम् अरक्तविकारम् तस्मिन् अरक्तविकारे नाम आदौ समाहारद्वन्द्वः ततः नञ् तत्पुरुषः अतः समाहारद्वन्द्वगर्भनञ तत्पुरुषः एषः समासः भवति इत्यर्थः एवं खलु कः अर्थः रक्तविकारभिन्ने अर्थे विद्यमानस्य तद्धितस्य इत्यर्थः नाम तद्धितप्रत्ययाः बहुषु अर्थेषु विहिताः बहवः तद्धितप्रत्ययाः बहुषु अर्थेषु विहिताः तत्र प्रकृतसूत्रे रक्तार्थे यः प्रत्ययः विहितः सः न भवतु अपि च विकारार्थे प्रत्ययः यः विहितः सः न भवतु इति अरक्तविकारे इत्यनेन उच्यते अग्रे कथयति वृद्धिशब्देन विहिता एव वृद्धिः इह विवक्षिता नाम वृद्धिशब्देन या वृद्धिः विधीयते वृद्धिशब्दमुच्चार्य या वृद्धिः विधीयते सा एव वृद्धिः अत्र विवक्षिता वर्तते प्रकारान्तरेण लब्धः कथञ्चित् लब्धः वृद्धिवर्णः यः कः आ इति अथवा ऐ इति अथवा औ इति ऐ औ अथवा आ इति एतादृशः वर्णः यदि प्रकारान्तरेण लब्धः वर्तते क्वचित् सः प्रकृते न गृह्यते परन्तु तत्र वृद्धिनिमित्तस्य प्रकृते तदेव वृद्धिशब्दम् उच्चार्य यत्र वृद्धिः विहिता भवति सा एव वृद्धिः प्रकृतसूत्रे विवक्षिता वर्तते इति अर्थः कुतः स्वीक्रियते व्याख्यानात् स्वीक्रियते व्याख्यानं कथं क्रियते लक्ष्यं दृष्ट्वा क्रियते लक्ष्याणि च क्व सन्ति इत्येतत् अस्माकं वाङ्मये सन्ति संस्कृतवाङ्मये सन्ति संस्कृत वैदिकवाङ्मयः अथवा लौकिकवाङ्मयः तत्र भवति ततः तानि लक्ष्यानि अर्थात् व्यवहृत प्रयोगम् आदाय एव खलु तस्य अन्वाख्यानाय व्याकरणं प्रवृत्तम् अस्तु भवतु तलाः किमाः वृद्धिशब्देन इत्यादिना किमुक्तं पश्यन्तु सूत्रार्थं पश्यन्तु अवधानेन
वृद्धिशब्देन महान् विचारः अस्मिन् सूत्रे अग्रे वर्तते, अतः एकैकोऽपि अंशः जागरूकतया श्रोतव्यः। सरलः, परन्तु सर्वोऽपि सरलः विचारः, परन्तु एकापि शृङ्खला मध्यभागात् यदि तत्र भग्ना भविष्यति तर्हि इतस्ततः अस्माकं यानं गमिष्यति। भवतु, तर्हि किं कथयति? वृद्धिशब्देन इत्यादिनां, नाम सूत्रार्थः द्रष्टव्यः। किं वृद्धिशब्देन विहिता या वृद्धिः, नाम वृद्धिशब्देन उच्चार्य विहिता या वृद्धिः, तद्धेतुः यः तद्धितः, तद्धेतुः नाम तस्याः हेतुः, तस्याः नाम कस्याः हेतुः? वृद्धेः हेतुः। यः तद्धितः नाम यः तद्धित प्रत्ययः णित् ङित् कित् यः कोऽपि यः वृद्धेः निमित्तं निमित्तभूतः भवति, यस्य कारणात् वृद्धिः उत्पन्नः भवति। वृद्धि किमुक्तं? तद्धेतुः यः तद्धितः, पुनश्च सः तद्धितः कीदृशः? अरक्तविकारार्थः, नाम रक्तार्थ भिन्नः, अपि च विकारार्थ भिन्नः सः तद्धित प्रत्ययः अपेक्षितः, यस्य तद्धित प्रत्ययस्य कारणेन एषा वृद्धिः उत्पन्ना भवति, अपि च एषा वृद्धिः वृद्धिशब्दम् आदाय च उत्पन्ना भवति। अतः तत्र कारणरूपः यः वर्तते तद्धित प्रत्ययः, सः प्रत्ययः रक्तार्थ भिन्नः स्यात्, अपि च विकारार्थ भिन्नः स्यात्। तदन्ता स्त्री, तदन्ता स्त्री किमुक्तं? नाम तादृश स्त्रीलिंगे विद्यमानः शब्दः। अयम् अर्थः कुतः लभ्यते चेत् अग्रे कथयति किम्? प्रत्ययग्रहण परिभाषा लभ्यं, व्याख्याता कथयति प्रत्ययग्रहणे तदन्ताः ग्राह्याः, प्रत्ययग्रहणे यस्मात् स विहितः तदादेश तदन्तस्य च ग्रहणमिति परिभाषा बलात्। सा च परिभाषा अस्माभिः स्त्री प्रत्यय प्रकरणे अतीव विस्तरेण पठिता आसीत्, भवन्तः स्मरेयुः। भवतु, तर्हि तस्याः परिभाषायाः बलात् प्रकृते अयमर्थः लभ्यते। नाम तदन्ता स्त्री नाम नाम तादृश, नाम पूर्वपदत्वेन अत्र भावः एषः सूत्रार्थकरणस्य, पूर्वपदत्वेन अत्र शब्दः अपेक्षितः स्त्रीलिङ्गस्थः। स्त्री इति अर्थः कुतः आयाति? स्त्रियाः पुंवदभाषितमुद्घाटनम् इति इत्यतः स्त्रियाः इति आयाति। प्रथमान्तते अत्र विपरिणम्यते। तर्हि स्त्री नाम स्त्री पूर्वपदं स्त्रीलिङ्गे विद्यमानं स्यात्, समीचीनम्। अपि च तत्र पूर्वपदे तत्र आदिः अच् वृद्धिसंज्ञकः स्यात्, समीचीनम्। अपि च सा वृद्धिः वृद्धिशब्दम् उच्चार्य विहिता स्यात्, तस्मिन् पूर्वपदे यत् पूर्वपदं स्त्रीलिङ्गे वर्तते, समीचीनम्। अपि च सा वृद्धिः या तत्र वृद्धिशब्दम् उच्चार्य विधीयते, तस्याः सा वृद्धिः कस्यचित् तद्धित प्रत्ययस्य कारणात् उत्पन्ना स्यात्। एवं खलु? यथा अण ठक् ठञ् कञ् किमपि तद्धित प्रत्ययस्य कारणात् सा उत्पन्ना स्यात्। सः च तद्धित प्रत्ययः यस्य कारणेन तत्र वृद्धिः उत्पन्ना भवति स्त्रीलिङ्गस्थे शब्दे, सः तद्धित प्रत्ययः रक्तार्थेन विहितः भवतु, अपि च विकारार्थे चापि न विहितः भवतु। एतत् सर्वमपि प्रकृते एतावान् प्रकृते समयः वर्तते, नाम एतावत् कण्डीषन्स् तत्र वर्तन्ते। अतः तादृशः तदन्ता स्त्री नाम तादृशं पूर्वपदम् अपेक्षितं प्रकृते यत् स्त्रीलिङ्गे भवतु, यस्मिन् वृद्धिवर्णः तद्धित प्रत्ययः च एकः, वृद्धिः च वृद्धिशब्दमादाय विहिता स्यात्, तस्याः वृद्धेः च कारणं तद्धित प्रत्ययः स्यात्। अतः तादृश स्त्रीलिङ्गशब्दः यः वर्तते, सः स्त्रीलिङ्गशब्दः स्त्रियाः पुंवदभाषितपुंसकादनम् इत्यनेन प्राप्यमाणः, अथवा अन्यैः सूत्रैः यानि यानि पुंवदभावविधायकानि अस्माभिः इतः पूर्वं सूत्राणि वार्तिकानि वा पठितानि, तेभ्यः
प्राप्यमाण तेभ्यः प्राप्तस्य पुंवद् भावस्य निषेधं प्राप्नोति। सा स्त्री नाम स्त्रीलिंगे विद्यमानः सः शब्दः इत्यर्थः। अतः न पुंवत्वं न भवति इति वर्तते सूत्रस्य अर्थः। इदानीम् अस्य सूत्रस्य अर्थं सम्यक् बुद्धौ संस्थाप्य वयं तावत् अग्रे उदाहरणानां सिद्ध्यर्थं इदानीम् अग्रे प्रवृत्तिं कुर्मः। प्रथमम् उदाहरणं किम्? स्रौघ्नी भार्यः। अस्मिन् उदाहरणे स्रौघ्नी इति स्त्री प्रत्ययान्तः शब्दः वर्तते, स्त्रीलिङ्गे विद्यमानः शब्दः वर्तते इत्यर्थः। प्रकृते स्रौघ्नी शब्दः यः वर्तते सः तादृशः एव अस्ति। नाम स्त्रीलिङ्गे विद्यमानः वर्तते, वृद्धिवर्णः तत्र वर्तते, अपि च सा वृद्धिशब्दम् उच्चार्य आगता वर्तते, अपि च तत्र कश्चन तस्याः वृद्धेः निमित्तभूतः कश्चन तद्धितप्रत्ययोऽपि वर्तते। स च प्रत्ययः रक्तार्थभिन्नः विकारार्थभिन्नश्च वर्तते। कथम् इति चेत् तत्सर्वं तु अस्य शब्दस्य इदानीं प्रक्रियां ज्ञात्वैव अस्माभिः ज्ञास्यते। अतः तां प्रक्रियां बोधयन्नस्ति अधुना व्याख्याता। किं कथयति पश्यन्तु। तत्र कथयति सृघ्नो देशः। कश्चन देशः वर्तते, तस्य नाम वर्तते सृघ्नः। तत्र भवः इत्यस्मिन् अर्थे अण प्रत्ययः भवति। स्त्रीलिङ्गे तत्र भवा इति अर्थः ग्राह्यः। तत्र भवः इति सूत्रमेव अस्ति। तत्र भवः तद्धितेषु पठिष्यते इत्यण्। तत्र अण प्रत्ययः भवति। का स्थितिः जाता? सृघ्न अण इति। यस्येति च इत्यनेन सृघ्न इत्यत्र घकारोत्तरवर्ति अकारस्य सृघ्न नकारोत्तरवर्ति अकारस्य लोपः भवति। कथयति इत्यकारलोपः। का स्थितिः जाता? सृघ्न अणः अवशिष्यते। णित्वात् आदिवृद्धिः। अण णित् अस्ति इति कृत्वा सृघ्न इत्यत्र विद्यमानः यः आदिः अच् तस्य स्थाने वृद्धिः भवति। एवं खलु? अतः स्रौघ्न स्रौघ्न इति सिद्ध्यति। अत्र अवधानं कुर्वन्तु। यः अणविहितः तत्कारणेन प्रकृते वृद्धिः अपि उत्पन्ना वर्तते। एवं खलु? णित्वात् आदिवृद्धिः केन कृता वर्तते इति चेत् तद्धितेषु चामादेः। तद्धितेषु चामादेः इति सूत्रे तु वृद्धिशब्दः नास्ति खलु, यद् वृद्धिः भवतु इति चेत् सत्यं तत्र नास्ति। परन्तु सूत्रार्थः कः तस्य? नाम ङिति तद्धिते प्रत्ययपरतः आद्यचः वृद्धिः भवति इत्युच्यते। तत्र वृद्धिशब्दः कुतः आगतः इति चेत् मृजेर्वृद्धिः इत्यस्मात् सूत्रात्, नाम गतसूत्रात् तत्र वृद्धिशब्दः आगच्छति। अतः तत्र वृद्धिशब्दः अस्ति एव। अतः वृद्धिशब्दम् आदाय एव तत्र वृद्धिशब्दम् उच्चार्य एव तत्र वृद्धिविधानम् उकारस्य स्थाने सृघ्न इत्यत्र विद्यमानस्य उकारस्य स्थाने भवति इत्यर्थः। समीचीनम्। आम्, तर्हि सा च वृद्धिः यं तद्धितप्रत्ययम् अणं निमित्तीकृत्य आगता वर्तते, सः अण् रक्तार्थेन विहितः, न च सः अण् विकारार्थे विहितः। सः अण् तु तत्र भवः इत्यस्मिन् अर्थे विहितः। ध्यानेन एते विषयाः श्रोतव्याः, यतः अग्रे प्रत्युदाहरणेषु अस्ति तत्र प्रयोजनं। भवतु। अग्रे कथयति व्याख्याता टिड्ढाण इति ङीप्। टिड्ढाणे द्वैसतघ्नमात्रचि इत्यादिना सूत्रेण तत्र ङीप् इति प्रत्ययः भवति। अत्र स्रौघ्न स्त्रियां स्त्रीत्वविवक्षां स्रौघ्न कुतः अण् प्रत्ययः अस्ति, यतः अण्णन्तत्वात् स्रौघ्न अण्। स्रौघ्न तत्र पुनः क्षन्तव्य स्रौघ्न ङीप् स्रौघ्न ई भत्वात् पुनः अकारलोपः स्रौघ्न ई स्रौघ्नी सुप्रत्ययः हल्ङ्यादिना सोर्लोपः स्रौघ्नी इति सिद्ध्यति। अधुना अस्माभिः प्रकृत उदाहरणे प्रवेष्टव्यम्। किमुदाहरणं? स्रौघ्नी भार्यः। तस्य च विग्रहः उच्यते। किम्? स्रौघ्नी भार्या यस्य
एवं रीत्या तस्य विग्रहः ज्ञातव्यः इति विग्रहः इति विग्रहो भवति इत्यर्थः। एवं खलु। तत्र स्त्रियाः पुंवद्भाषित इति प्राप्यते, पुंवद्भावः प्राप्यते। यतः तस्मै स्त्रियाः पुंवद् इत्यस्य कृते यद्यदपेक्षं तत्तत् सर्वं प्रकृते वर्तते, परन्तु वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे नाम वृद्धिनिमित्तस्य स्त्रीलिंगे वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे यत् स्त्रीलिंगत्वं वर्तते, यः स्त्रीलिंगशब्दः वर्तते तस्य स्त्रीलिंगशब्दस्य पुंवत्वं न भवति इति अर्थः अस्माभिः दृष्टः एव अस्ति। प्रकृते तस्य संगतिरपि अस्ति, अतः तेन प्राप्तः पुंवद्भावः निषिध्यते। अतः स्रौघ्नी इति पुंवद्भाव निषेधे सति तत्र ङीपः निवृत्तिः न भवति। अतः स्रौघ्नी इति तथैव तिष्ठति। यदि पुंवद्भावः स्यात् तर्हि तु स्रौघ्नभार्यः इति अनिष्टः प्रयोगः स्यात्। स च प्रयोगः प्रकृते न भवेत् इति कृत्वा अत्र स्रौघ्नीभार्यः पुंवद्भावनिषेधः उच्यते। समीचीनम् इति एकमुदाहरणं दृष्टम्। इदानीं वृद्धिनिमित्तस्य इत्यादि सूत्रस्य अग्रिममुदाहरणं वयं पश्यन्तः स्मः। अग्रिममुदाहरणं वर्तते माथुरीयते इति। उदाहरणद्वयं युगपत् व्याख्यायमानं वर्तते। केन? व्याख्यात्रा। सः कथयति माथुरी मानिनी इति। आदौ उभयोः उदाहरणयोः तत्र रूपसिद्धिं वदिष्यति, पश्चात् तत्र पुंवद्भावस्य प्राप्तौ सति निषेधम् अपि कथयिष्यति। तत्र आदौ माथुरीयते इति विषये कथयति। किं कथयति? आदौ माथुरी इति शब्दस्य एव रूपसिद्धिप्रकारं कथयति। किं कथयति? मथुरायां भव माथुरी। कथं? तत्र मथुरा इति शब्दात् अग्रे कथयति तत्र भवः इत्यणु। का स्थितिः जाता? मथुरा अणु यस्येति आकारलोपः, नाम मथुरा इत्यत्र रेफोत्तरवर्ति यः आकारः अस्ति तस्य आकारस्य लोपः भवति। किमायातं? मथुर् अ आदिवृद्धिः केन? तद्धितेषु चामादेः इत्यनेन माथुर् अ माथुर्रा स्त्रीत्वविवक्षायां टिड्ढाणयद्वयस्य इत्यनेन ङीप् माथुर्रा इ। पुनः तत्र यस्य चेत्यनेन अकारलोपः माथुर् इ माथुरी। पुनः माथुरी इत्यस्मात् सुप्रत्ययः लोपे सति माथुरी इति सिद्ध्यति। अग्रे तत्र का प्रक्रिया इति चेत् तदेव यथा अस्माभिः पूर्वम् एतायते श्येनायते इत्यादि निरूपाणि, श्येतायते इत्यादि निरूपाणि निर्मितानि, तद्वद् अत्रापि काचित् प्रक्रिया वर्तते। किं कथयति? माधुरीवाचरति इत्यर्थे कर्तुः क्यङ्सलोपश्च इति क्यङ्। कस्मात् शब्दात्? माथुरी इति शब्दात्। का स्थितिः जाता? माथुरी क्यङः किम् अवशिष्यते? य अवशिष्यते। अतः माथुरी य इति स्थितिः लब्धा। माथुरी य इत्यवस्थायां तत्र कथयति सनाद्यन्ताधातवः इत्यनेन माथुरीय इत्येतावतः समुदायस्य धातुसंज्ञा भवति। ततः धातुत्वाल् लडादि लटि तिपि शपि गुणे इत्यादि कृते तत्र माथुरीयते इति प्रयोगः भवति इत्यर्थः। समीचीनम् इति रूपं साधितम्। अग्रे द्वितीयमपि रूपं साधयन् अस्ति अधुना। किं? माथुरी मानिनी। तत्र माथुरीं मन्यते माथुरी मानिनी इति। तत्र माथुरी अम् मन् णिनिः केन सूत्रेण? मन् धातुः वर्तते, मनः इत्यनेन णिनि प्रत्ययः भवति। का स्थितिः आयाति? माथुरी अम् मन् णिनिः। णिनिः इत्यस्य इन् अवशिष्यते। एवं खलु। उपधा वृद्धिः केन? अत उपधायाः इत्यनेन मन् इत्यत्र अकारस्य आ इति वृद्धिः भवति इत्यर्थः। अतः तत्र किमायातं? माथुरी
मानिन् इति आयातम् उपपदसमासः केन उपपदमतिङ् इत्यनेन उपपदसमासः सुबलुक् सुपां लुक् भवति नाम अम् यः मध्ये अस्ति मथुरी माथुरी अम् इति तस्य लुक् भवति माथुरी मानिन् इति आयाति शब्दः मूलशब्दः माथुरी मानिन् इत्यत्र कथयति अग्रे नान्तत्वात् ङीप् अर्थात् उगितश्च इति न ऋन्नेभ्यो ङीप् इत्यनेन सूत्रेण तत्र ङि प्रत्ययः भवति अतः माथुरी मानिन् ई माथुरी मानिनी इति प्रयोगः सिद्ध्यति सुप्रत्ययः आयाति तेन हल्ङ्यादिना सोर्लोपः भवति माथुरी मानिनी इति रूपस्य सिद्धिं वयं प्राप्नुमः तत्र कथयति इदानीम् उदाहरणद्वयमपि साधितं युगपत् माथुरीयते इत्यपि साधितं माथुरी मानिनी इत्यपि साधितं तत्र कथयति इह उभयत्रापि क्यङ् मानिनोश्च इति प्राप्तं पुंवत्वं निषिध्यते कथं पश्यन्तु माथुरीयति इत्यत्र क्यङ् आसीत् क्यङि परतः क्यङ् मानिनोश्च इत्यनेन पुंवद्भावः प्राप्तः माथुरी इत्यस्य अपि च माथुरी मानिनी इत्यत्र मानिन् इति शब्दे परतः पुंवद्भावः प्राप्तः केन क्यङ् मानिनोश्च इत्यनेन परन्तु वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इत्यनेन सूत्रेण तत्र प्राप्तस्य पुंवद्भावस्य निषेधः क्रियते यथा माथुरी इति यः शब्दः अस्माभिः साधितः तत्र अणम् इति तद्धित प्रत्ययं निमित्तीकृत्य वृद्धिशब्दमुच्चार्य तद्धितेषु चामादेः इत्यनेन वृद्धिवर्णः लब्धः वर्तते आ इति यद्यपि तत्र इदमपि अवधानं कर्तव्यं यत् सत्यं न मया तु चिन्तितं मूलशब्दः माथुरी इत्येव अस्ति न मूलशब्दः मथुरा खलु सत्यम् अतः वृद्धिशब्दमुच्चार्य तत्र वृद्धिवर्णः लब्धः अस्ति अस्थाने आ इति एवं खलु अतः तत्र अपि च सः प्रत्ययः अणप्रत्ययः भवार्थे एव विहितः वर्तते तत्र भवः इत्यस्मिन् अर्थे एव विहितः वर्तते स च प्रत्ययः तत्र रक्तविकारार्थः नास्ति रक्तार्थः नास्ति न च विकारार्थः अस्ति अतः वृद्धिनिमित्तस्य इत्यादिना सूत्रेण पुंवद्भावस्य निषेधो भवति इत्यर्थः एवं खलु इति एतावत् पर्यन्तम् उदाहरणानि उदाहृतानि नाम वृद्धिनिमित्तस्य इत्यस्य उदाहरणानि उक्तानि इदानीम् अग्रे प्रत्युदाहरणानि वक्ष्यन्ते अतः इदानीं वयं सूत्रार्थं जानीमः उदाहरणेषु तस्य प्रवृत्तिं जानीमः सूत्रस्य अपेक्षितम् एकमपि पुंवद्भावनिषेधार्थं यन्निमित्तं वर्तते तत् सर्वमपि निमित्तं वयं सम्यक् जानीमः अतः प्रत्युदाहरणानाम् अपि अवगमनाय क्लेशः न भविष्यति पृच्छति सर्वादौ किं पृच्छति वृद्धिनिमित्तस्य किम् इति वृद्धिनिमित्तस्य तद्धितस्य इत्युक्तं खलु नाम वृद्धिनिमित्तस्य इति कुतः तस्य विशेषणं दत्तम् इति नाम सः तद्धितप्रत्ययः वृद्धिनिमित्तः एव भवतु नाम तद्धितप्रत्ययेन वृद्धिः तत्र अवश्यम् उत्पद्येत इति कुतः उक्तम् इति चेत् तद्विषये कथयति किम् मध्यम भार्यः कथयति अग्रे मध्ये भवा मध्यमा प्रकृते मध्यान्मः इति एकं सूत्रमस्ति कथयति अग्रे तदपि मध्यान्मः इति मध्यान्मः इत्यनेन सूत्रेण तत्र भवः इत्यस्मिन् अर्थे मध्यशब्दात् मः इति प्रत्ययः क्रियते पूर्वं तु अणकृतः तत्र भवः इत्यस्मिन्नेव अर्थे परन्तु तत्र भवः इत्यस्मिन् अर्थे केवलः अण एव भवति इति नास्ति अन्येपि प्रत्ययाः भवितुम् अर्हन्ति तेषु मः इत्यपि एकः वर्तते तञ्च वयं तद्धितप्रकरणे विस्तरेण पठिष्यामः अतः मध्यान्मः इति मः मध्यशब्दात् मः इति प्रत्ययः भवति खलु ततः म प्रत्यये सति मध्यम इति शब्दः निर्मितः भवति स्त्रीत्वविवक्षायां तत्र मध्यमा टापि सति मध्यमा इति प्रयोगः भवति ततः विग्रहः क्रियते किं मध्यमा भार्या यस्य
इति विग्रहः क्रियते। इत्यस्मिन् विग्रहे स्त्रियाः पुंवद्भाषितपुंसकादनौ इत्यनेन मध्यमा इति शब्दस्य पुंवद्भावः भवति। अतः पुंवद्भावे सति तत्र मध्यम इति शब्दः लभ्यते। मध्यम भार्यः, भार्या इत्यस्य तु ह्रस्वः गोस्त्रीयोरुपसर्जनस्य इति अस्माभिः असकृत चर्चितः। अतः मध्यम भार्यः इति प्रयोगः भवति। एवं खलु तत्र कथयति अग्रे, अत्र मप्रत्ययस्य तद्धितस्य वृद्धिनिमित्तत्वाभावान्न पुंवत्व निषेधः इति। पश्यन्तु, मध्यमशब्दे मध्यशब्दात् म इति प्रत्ययः विहितः। तस्मिन् मध्यमशब्दे प्रथमं मध्य इत्यस्मिन् शब्दे मकारोत्तरवर्ती अकारः यः वर्तते तस्य अकारस्य वृद्धिं कर्तुं यत्किमपि निमित्तमेव नास्ति। तद्धितेषु परतः वृद्धिं कर्तुं निमित्ताः त्रिविधः एव निमित्तभूताः त्रिविधः एव प्रत्ययाः भवन्ति। णित् प्रत्ययाः, ञित् प्रत्ययाः, कित् प्रत्ययाश्च। प्रकृते मः इति अनुबन्धरहितः प्रत्ययः वर्तते। कोऽपि तत्र अनुबन्धः एव न योजितः तर्हि सः वृद्धिं कर्तुं निमित्तभूतोऽपि न भवति। अतः तादृशः अयं प्रत्ययः यः वृद्धिनिमित्तः नास्ति, तादृशः अयं तद्धितप्रत्ययः यः वृद्धिनिमित्तः नास्ति। अतः तत्र यदि सूत्रे वृद्धिनिमित्तस्य इति नोच्येत तर्हि तु सूत्रं तद्धितस्य रक्तविकारे इति एतावदेव यदि उच्येत तर्हि प्रकृते वृद्धिनिमित्तभिन्न तद्धितप्रत्यये परतः सचकः म इति प्रत्ययः, तस्मिन् परतः प्रकृते आदिवृद्धेः अप्रसंगे सत्यपि तत्र पुंवद्भावस्य निषेधः स्यात्। पुंवद्भावस्य यदि निषेधः स्यात् तर्हि मध्यमा भार्यः इति प्रयोगः स्यात्, परन्तु स तु प्रयोगः अनिष्टः। प्रयोगस्तु अपेक्षितः मध्यमभार्यः इत्येव। अतः तत्र पुंवद्भावस्य तत्र निषेधः एव न प्रवर्तते। कुतः? वृद्धिनिमित्तस्य इति पदग्रहणसामर्थ्यात्। समीचीनम्। इदं प्रथमं प्रत्युदाहरणं दृष्टम्। इदानीम् अग्रिमं प्रत्युदाहरणम् अस्माभिः अवलोक्यमानं वर्तते। अग्रिमं प्रत्युदाहरणं वर्तते किं कथयति? तद्धितस्य किम् इति तस्य प्रत्युदाहरणं दीयते। काण्डलावभार्यः इति कथयति। काण्डलावभार्यः तत्र आदौ काण्डलावी इति शब्दं निर्माति। काण्डलावी इति शब्दः कथं सिद्ध्यति इति। यतोहि काण्डलावभार्यः इत्यस्य विग्रहः करिष्यते अग्रे। काण्डलावी भार्या यस्य सः काण्डलावभार्यः इति। तर्हि तत्र उच्यते काण्डं लुनातीति काण्डलावी। काण्डं कदाचित् तृणविशेषस्य अपि पर्यायशब्दः स्यात्। कोशः द्रष्टव्यः भवतु। अथवा कश्चन पदार्थः तस्य लवनं करोति। लवनं नाम छेदनं, कर्तनं करोति। लूञ्छेदने इति क्रयादिगणस्थः धातुः तस्य लुनाति इति प्रयोगः भवति। अतः काण्डं लुनाति इति काण्डलावी। यथा कुम्भं करोति इति कुम्भकारः, तद्वत् काण्डं लुनाति इति काण्डलावी। तत्र कर्मण्येन, यथा तत्र कर्मण्येन इत्यनेन कर्मणि उपपदे अणप्रत्ययः विधीयते स्म, तद्वत् अत्रापि अणप्रत्ययः कृतसंज्ञकः विधीयते। तर्हि प्रकृते काण्डम् इति कर्मणि उपपदे सति प्रकृते धातुः अस्ति लूञ्छेदने। लु इति धातोः अणप्रत्ययः क्रियते। का स्थितिः आयाति? काण्ड लु अण एवं खलु। इत्यवस्थायाम् अचोण्यणिति इत्यनेन सूत्रेण अजन्तस्य अंगस्य लु इत्यस्य वृद्धिः क्रियते। उ स्थाने औ इति भवति। का स्थितिः? सुब्लुक् अपि कुर्वन्तु। सुब्लुकः परं का स्थितिः आयाता? काण्ड लौ अ। प्रकृते अवधानम् अवश्यं कुर्वन्तु। यः अणप्रत्ययः लु धातोः विहितः सः प्रत्ययः
कृत् प्रत्ययः अपि च वयम् उदाहरणं पश्यन्तः स्म तद्धितस्य किम् नाम सूत्रे यदि तद्धितस्य इति पदं न स्यात् तर्हि का आपत्तिः स्यात् तत्रापि बुद्धिः कर्तव्या प्रकृत उदाहरणस्य सिद्ध्यर्थमपि बुद्धिः कर्तव्या अतः किं कथ्यते कर्मण्यनिति अण् प्रत्ययः स च कृत् नाम कृतसंज्ञकः एवं खलु तर्हि काण्ड लौ इत्यवस्थायाम् अग्रे कथयति आवादेशः नाम एचोयवायावः इत्यनेन आवादेशः भवति काण्ड लाव् अ उपपदसमासः नाम उपपदमतिङ् इत्यनेन समासः भवति काण्डलाव काण्डलाव इति अण्णन्तः प्रयोगः अण्णन्तः शब्दः वर्तते इति कृत्वा टिड्ढाणै द्वये सजदघ्नै मात्र च तय पठक्ठैं कैं कोरपः इत्यनेन सूत्रेण तत्र ङीप् इति प्रत्ययः भवति काण्डलाव ई काण्डलाव ई इत्यवस्थायां वकारोत्तरवर्तीयः अकारः वर्तते तस्य लोपः भवति काण्डलाव ई काण्डलावि सु हल्ङ्यादिना लोपः काण्डलावी इति सिद्ध्यति ततः विग्रहः क्रियते किम् काण्डलावी भार्या यस्य इति विग्रहः अग्रे कथयति पुंवत्वात् ङीपो निवृत्तिः काण्डलावी भार्या इत्यवस्थायां स्त्रियाः पुंवद्भाषपुंसकादनु स्त्रियामपूर्णी प्रियादिषु इत्यनेन सूत्रेण पुंवत्वं भवति पुंवत्वे सति काण्डलाव भार्यः भार्या इत्यस्य गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वे सति काण्डलावी भार्यः इति प्रयोगः सिद्ध्यति ङीपः निवृत्तौ सत्याम् एवं किल तत्र कथयति अत्र अणः कृत्वात् तद्धितत्वाभावात् न पुंवत् निषेधः एवं खलु प्रकृते यदि तदेव प्रकृते यः विहितः अण् वर्तते सः तु कृत् प्रत्ययः वर्तते तद्धित प्रत्ययः नास्ति यदि तु सूत्रे तद्धितस्य इति नोच्येत तर्हि सूत्रं कियत् स्यात् वृद्धिनिमित्तस्य च अरक्तविकारे नाम वृद्धिनिमित्ते तादृशे प्रत्यये परतः वृद्ध्यर्थं निमित्तभूतः तादृशः प्रत्ययः यः अरक्तविकारार्थः सः अरक्तविकारार्थस्तु तर्हि यः कोऽपि प्रत्ययः भवितुमर्हति तद्धितसंज्ञकोऽपि भवितुमर्हति अथवा कृतप्रत्ययोऽपि भवितुमर्हति एवं खलु अतः तत्र तथा यदि तद्धितस्य इति पदनिवेशः न क्रियेत तर्हि अणम् इति कृतसंज्ञकं प्रत्ययं निमित्तीकृत्यापि यत्र वृद्धिः उत्पन्ना वर्तते तादृश स्त्रीप्रत्ययान्तस्यापि प्राप्तस्य पुंवद्भावस्य निषेधः वृद्धिनिमित्तस्य रक्तविकारे इत्यनेन सूत्रेण निषेधः स्यात् तन्मा भूत् अतः तद्धितस्य इत्युक्तं तद्धितस्य इत्युक्ते सति तु प्रकृते वृद्धिः या उत्पन्ना सा तद्धित प्रत्ययं निमित्तीकृत्यैव न उत्पन्ना इति कृत्वा तत्र पुंवद्भाव निषेधस्य प्राप्तिरेव नास्ति यदि तर्हि काण्डलावी इत्यत्र पुंवद्भावद्वारा काण्डलाव इति शब्दः लभ्यते काण्डलाव भार्यः इति समस्तपदं निर्मितं भवति अतः तद्धितस्य इति पदग्रहणस्य प्रयोजनं काण्डलावभार्यः इत्यादिषु दृश्यते इत्यर्थः समीचीनम् इत्येवञ्च अस्माभिः द्वितीयं प्रत्युदाहरणं दृष्टम् इदानीं वयं तृतीयं प्रत्युदाहरणं पश्यामः तृतीयं प्रत्युदाहरणं भवति कथयति अग्रे वृद्धिशब्देन किम् इति सूत्रार्थः कृतः किं कः कृतः व्याख्यानबलात् सह सूत्रार्थः कृतः कः वृद्धिशब्देन विहिता या वृद्धिः तद् वृद्धिनिमित्तस्य इत्यनेन अयम् अर्थः लभ्यते व्याख्यानात् इति यदुक्तं वृद्धिशब्देन इति तद् कुतः उक्तं तस्य वचनस्य किं प्रयोजनम् अस्ति तदिदानीं प्रतिपाद्यमानं वर्तते किम् तावद्भार्यः इत्यत्र पुंवद्भावनिषेधः यथा न स्यात् तदर्थं वृद्धिशब्देन इत्युक्तम् एवं वा तर्हि किं तावद्भार्यः इत्यत्र तकारोत्तरवर्तीयः आकारः लब्धः वर्तते सः आकारः वृद्धिशब्देन लब्धः न वर्तते वा इति चेत् सत्यं सः आकारः
वृद्धि शब्देन लब्धः नास्ति। यद्यपि आ इति वृद्धि वर्णः सत्यं, वृद्धि वर्णः अस्ति इति अङ्गीकुर्मः, परन्तु वृद्धि विधानेन, वृद्धि शब्दमुच्चार्य वृद्धि विधानेन सः आकारः न लब्धः वर्तते। अतः कृत्वा तत्र पुंवदभावस्य निषेधोऽपि न भवति, नाम पुंवदभावः भवत्येव इत्यर्थः अस्तु। तर्हि कथं सः शब्दः वृद्धिशब्दमुच्चार्य न लब्धः वर्तते इति चेत् तत् अग्रे उच्यते। तस्य इदानीं रूपसिद्धिः द्रष्टव्या। रूपसिद्धिः अग्रे वर्तते। तत्परिमाणम् अस्य अस्ति, तत्परिमाणम् अस्य, तत्परिमाणम् अस्याः तावती इत्युच्यते खलु। तत्र अस्ति कश्चन विशेषः, विशेषः नाम प्रक्रियागतविशेषः एव वर्तते, महांस्तु विशेषः तावान् नास्ति। तं प्रक्रियागतं विशेषं वयम् अग्रिमपाठे पठिष्यामः। अतः तृतीयं प्रत्युदाहरणम् आरब्धं वर्तते, न समाप्तं वर्तते, परन्तु तस्य समग्रः विचारः अस्माभिः अग्रिमपाठे विचारयिष्यते। अद्य तावत् वयम् अत्रैव मङ्गलं विधाय अद्यतनपाठाय अत्रैव विरामं दद्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।